श्रीमद्वाग्भटविरचितम् अष्टाङ्गहृदयं सूत्रस्थानं ऋतुचर्याध्यायः। श्लोकः। वर्षाशीतोचिताङ्गानां सहसैवार्करश्मिभिः तप्तानां सञ्चितं वृष्टौ पित्तं शरदि कुप्यति तज्जयाय घृतं तिक्तं विरेको रक्तमोक्षणं। समासः। वर्षाशीतोचिताङ्गानां वर्षा च शीतः च तयो उचितानि अंगानि तेषाम् अर्कस्य रश्मिभिः अर्करश्मिभिः रक्तमोक्षणं रक्तस्य मोक्षणं। संधिः। वर्षा शीतोचिताङ्गानां प्लस सहसा अनुस्वार संधि मोनुस्वारः। सहसा प्लस एव वृद्धि संधि वृद्धिरादैच्। एव प्लस अर्करश्मिभिः सवर्ण दीर्घ संधि अकस्सवर्णे दीर्घः। तप्तानां प्लस संचितम् अनुस्वार संधि मोनुस्वारः। संचितं प्लस वृष्टौ अनुस्वार संधि मोनुस्वारः। पित्तं प्लस शरदि अनुस्वार संधि मोनुस्वारः। घृतं प्लस तिक्तम् अनुस्वार संधि मोनुस्वारः। तिक्तं प्लस विरेको अनुस्वार संधि मोनुस्वारः। विरेकः प्लस रक्तमोक्षणं विसर्ग संधि हषि च। तत् प्लस जयाय ष्टुत्व संधि स्तोः श्चुनाश्चुः। संधि इनसाइड समास। शीत प्लस उचित गुण संधि आद् गुणः। अंतर्लिंग विभक्ति वचनानि। वर्षा शीतोचितांगानां अकारांत नपुंसकलिंग षष्ठी विभक्ति बहुवचनम्। सहसा अव्ययम्। एव अव्ययम्। अर्करश्मिभिः इकारांत पुल्लिंग तृतीया विभक्ति बहुवचनम्। तप्तानाम् अकारांत नपुंसकलिंग षष्ठी विभक्ति बहुवचनम्। संचितम् अकारांत नपुंसकलिंग प्रथमा विभक्ति एकवचनम्। वृष्टौ इकारांत स्त्रीलिंग सप्तमी विभक्ति एकवचनम्। पित्तम् अकारांत नपुंसकलिंग प्रथमा विभक्ति एकवचनम्। शरदि दकारांत स्त्रीलिंग सप्तमी विभक्ति एकवचनम्। कुप्यति क्रियापदम्। तत् शब्दः नपुंसकलिंग प्रथमा विभक्ति एकवचनम्। जयाय अकारांत पुल्लिंग चतुर्थी विभक्ति एकवचनम्। घृतम् अकारांत नपुंसकलिंग प्रथमा विभक्ति एकवचनम्। तिक्तम् अकारांत नपुंसकलिंग प्रथमा विभक्ति एकवचनम्। विरेकः अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम्। रक्तमोक्षणम् अकारांत नपुंसकलिंग प्रथमा विभक्ति एकवचनम्। पदार्थः। वर्षा शीतोचितांगानां द बॉडी और बॉडी पार्ट्स which are adjusted with the rain and cold. सहसा suddenly. एव only. अर्करश्मिभिः by the rays of the sun. तप्तानां of the hot ones. संचितं accumulated. वृष्टौ in the rain. पित्तं bile. शरदि in autumn. कुप्यति aggravates. तत् that. जयाय for curing. घृतं घी. तिक्तं bitter. विरेकः purgation therapy. रक्तमोक्षणं bloodletting. अन्वयः। वृष्टौ वर्षाशीतोचितांगानां शरदि सहसा अर्करश्मिभिः तप्तानां संचितं पित्तं कुप्यति एव। तत् जयाय घृतं तिक्तं विरेकः रक्तमोक्षणं च उपयोजयेत्। अर्थः। In Varsha Ritu, rainy season, the body is accustomed to the cold atmosphere and hence pitta is accumulated but fails to aggravate due to the frigid atmosphere. When the sun rays escalate heat in the ensuing Sharad Ritu, autumn season, the body becomes suddenly hot and hence the accumulated pitta aggravates to cause various diseases. To pacify aggravated pitta, the use of ghee prepared with tikta dravyas, drugs with bitter taste, virechana, purgation, and rakta mokshana, bloodletting are advocated. Dhanyavadaha.